सुप्रभातं छात्रः सरस्वती संस्कृतभाषासोपानं चतुर्थभागः चतुर्थी कक्षानिमित्तः चतुर्थपाठः छात्रः अहं पुस्तकपठनं करिष्यामि यूयं पठिष्यथ। चतुर्थपाठः हस्ततः सुधाखण्डं पतति। कुतः सुधाखण्डं पतति? हस्ततः सुधाखण्डं पतति। शबरी नदीतः जलम् आनयति। शबरी कुतः जलम् आनयति? शबरी नदीतः जलम् आनयति। माधवः गृहतः आगच्छति। माधवः कुतः आगच्छति? माधवः गृहतः आगच्छति। पर्वततः प्रस्तरः पतति। कुतः प्रस्तरः पतति? पर्वततः प्रस्तरः पतति। पिता कार्यालयतः गच्छति। पिता कुतः गच्छति? पिता कार्यालयतः गच्छति। पूजकः मन्दिरतः आगच्छति। पूजकः कुतः आगच्छति? पूजकः मन्दिरतः आगच्छति। पिलामाने तमे प्रसंगटी को बारंबार पढ़िब। एबे मु शब्दर अर्थ गुड़िक कहूछि। हस्ततः हातरू, नदीतः नदीरू, प्रस्तरतः पत्थररू, कुतः केउठारू, कार्यालयतः कार्यालयरू, चक सुधाखण्डम चक। पिलामाने शब्दर अर्थ को मन दे शुणी। पिलामाने एबे मु संस्कृत को मातृभाषा रे कहूछि शुणिबा। मातृभाषया अनुवादं कुरुत। हस्ततः सुधाखण्डं पतति। हातरू चक खड़ीटी पड़ुछि। हस्ततः अर्थ हातरू, सुधाखण्डम अर्थ चक खड़ी, पतति अर्थ पड़ुछि। हातरू चक खड़ीटी पड़ुछि। कुतः सुधाखण्डम पतति? कुतः अर्थ केउठा। केउठारू चक खड़ीटी पड़ुछि। शबरी नदीतः जलम आनयति। शबरी नदीरू पानी आणुछि। शबरी कुतः जलम आनयति? शबरी केउठारू पानी आणुछि। माधवः गृहतः आगच्छति। माधव घरु आसुछि। आगच्छति अर्थ आसुछि। माधवः कुतः आगच्छति? माधव केउठारू आसुछि। पर्वततः प्रस्तरः पतति। पर्वततः अर्थ पर्वतरू, प्रस्तरः अर्थ पत्थर, पतति अर्थ पड़ुछि। पर्वतरू पत्थर पड़ुछि। कुतः प्रस्तरः पतति? कुतः अर्थ केउठारू, केउठारू पत्थर पड़ुछि। पिता पिता अर्थ बापा। कार्यालयतः कार्यालयरू, गच्छति अर्थ जाउछन्ति। पिता कार्यालयतः गच्छति। बापा कार्यालयरू जाउछन्ति। पिता कुतः गच्छति? बापा केउठारू जाउछन्ति। पूजकः मन्दिरतः आगच्छति। पूजक मन्दिररू आसुअछि। पूजकः कुतः गच्छति? पूजक केउठारू आसुअछि। पिलामाने तुमे भिडियोटी को बारंबार देखिब आ जहाँ कहली ताको मन दे शुणिब आ खातारे मध्य लिखिब। धन्यवाद।